प्रमाण इदानीं तत्र भवतः पाठयिष्यन्ति ततः निदेशक महोदयान् आदौ सर्वप्रथमं प्रार्थये गुरुचरणानां स्वागतं कुर्वन्तु दान्तो प्रदाने पुनः धन्यवादः महोदयेभ्यः। इदानीं साक्षात् गुरुचरणाः अस्मान् किञ्चित् तथा पाठयिष्यन्ति अतः तान् साक्षात् कुर्वन्ति। पंडिताः अत्र अस्मिन् कार्यक्रमे समवेताः सन्ति। यान् श्रोतुम् अध्यापकाः आचार्याः अपि कामयन्ते ते स्वयम् आगताः सन्ति इति अस्माकं सर्वेषां सौभाग्यमेव। इतः प्रागपि मम प्रकोष्ठे एते आचार्याः इतरे च आचार्याः उपविष्टाः आसन्। तत्रापि कक्षा प्रचलति स्म। तत्रापि शास्त्रस्य चर्चा आसीत्। अतः अत्र यदि कश्चित् अध्यापकः भवतः सर्वान् अध्यापयति चेत् तदा यदि एतादृशाः विद्वांसः रिक्ताः भवन्ति तदा ते कार्यालये मत्सकाशेऽपि शास्त्रस्य चर्चां कुर्वन्त्येव। अतएव उक्तं काव्यशास्त्रविनोदेन कालो गच्छति धीमतां व्यसनेन च मूर्खाणां निद्रया कलहेन वा। इदानीं या अवसरः यादृशः पाठः चलति यादृशं चाध्यापनं भवति तेन मन्ये भवन्तः सर्वे सन्तृप्ताः सन्त्येव। तथापि ईषत् मया चर्चा क्रियते यत् अत्र प्रातःकाले प्रकोष्ठे चर्चा आसीत् यत् कालिदासस्य अथवा अस्माकं ये प्राक्तनाः अन्ये विद्वांसः आसन् तेषां कियद् वैशिष्ट्यम् आसीत् कियच्च वैदुष्यम् आसीत् यत्र कुत्र कः शब्दः प्रयोक्तव्यः सत्स्वपि पर्याय शब्दे स्वनेतेषु कः शब्दः कुत्र प्रयोक्तव्यः एतस्मिन् विषये तैः आचार्यैः कीदृशं गभीरं चिन्तनं कृतम् इति अस्माभिः विलोक्यते। रघुवंशस्य द्वितीये सर्गे एव प्रारम्भे मया इदानीमेव दृष्टः। तत्र यदा रात्रिर्गच्छति पुनः प्रातः आगच्छति तदा स राजा दिलीपः गां गृहीत्वा स्वीकृत्य च तां चारणाय वनं प्रस्थितः भवत्येव। तत्र कीदृशीं गां धेनुं नन्दिनीं वा स नयति राजा दिलीपः। तत्र धेन्वः विशेषणं तत्र दत्तमस्ति। तत्र पदद्वयम् अस्ति। एकस्मिन् पदे यत्र श्लोकस्य आदौ एव वर्तते जाया प्रतिग्राहित गन्धमाल्या। तत्र जाया प्रतिग्राहित गन्धमाल्या जाया राज्ञा दिलीपस्य या पत्नी सुदक्षिणा तया प्रदत्ता या माला तां मालां या सुदक्षिणा स्वीकृतवती तां सुदक्षिणाम् इत्येकं विशेषणं तत्र दत्तमस्ति। अपरच्च तत्र तां सुदक्षिणां नहीं गां तां गां नन्दिनीं
एवं च अपरं विशेषणम् अस्ति पीत प्रतिबद्ध वत्साम, अर्थात यस्याः नंदिन्याः वत्सः दुग्धं पीतम् अस्ति, एवं च दुग्धपानानन्तरं यस्य स वत्सः बद्धः अस्ति, अर्थात दुग्धं पायित्वा यः इदानीं स्वस्था अस्ति, सुमना अस्ति, नंदिनी तां नंदिनीं नीत्वा गच्छति। अत्र जाया शब्दस्य प्रयोगः अस्ति, पत्नी शब्दस्य प्रयोगः नास्ति, भामा शब्दस्य प्रयोगः नास्ति, जाया शब्दस्य प्रयोगः अस्ति। यद्यपि भामा स्त्री, पत्नी, सहधर्मी, धर्मपत्नी इति अनेके पर्याय शब्दाः सन्ति। तत्र जाया शब्दस्य प्रयोगः कथं कृतमिति तत्र सूक्ष्मेक्षिकया विचारः क्रियते चेत् तदा पुत्रकामः दिलीपः अस्ति। अतः जाया सा एव भवति, जनयितुं योग्या भवति, जायते यस्यां या यतः सा जाया उच्यते इति। धर्मशास्त्रेषु अपि वर्तते यः पुमान् भवति स स्वकीयं सूक्ष्मं शरीरं जायायां संस्थाप्य पुनः नवरूपेण पुनः जायते। स कश्चित् अन्यो जनः न भवति, स्वयमेव रूपान्तरेण नूतनो भूत्वा आगच्छति। तत्र अस्माकं स्मृतिवचनमपि प्रमाणम् अस्ति, आत्मा वै जायते पुत्रः इति। अतः इदानीं पुत्रोत्सुकः राजा अस्ति, अतः स्वस्य पत्न्याः कृते तत्र जाया शब्दस्य प्रयोगः कृतः अस्ति इति ग्रन्थकारस्य प्रयोगवैचित्र्यं दृश्यते। पुनश्च अग्रिमे काले निवर्त्य राजा दयितां दयालुः इति प्रयोगः दृष्टः। तत्र जाया शब्दः नास्ति, तत्र दयिता शब्दस्य प्रयोगः अस्ति। भवन्तः पश्यन्तु, तत्र राज्ञा विशेषणं दत्तमस्ति दयालुः। स कीदृशः दयालुः अस्ति? दया कर्तुं शीला अस्ति। यत् स जानाति यदि मम धर्मपत्नी मया सह वनं गच्छति चेत् तदा सा श्रान्ता भविष्यति। यतो स्त्री अबला भवति, अबला इत्यस्य वनरहिता अर्थः नास्ति, सुकोमला भवति। अतः कदाचित् सा श्रान्ता न भवेत् इति कृत्वा स दयालुः दयितां निवर्त्य तत्रैव संस्थाप्य धेनुं नीत्वा गच्छति इति। परञ्च सा धर्मपत्नी अस्ति, यत्र यत्र पतिर्गच्छेत् तत्र तत्र स्त्रियापि गन्तव्यम् इति शास्त्रीयं वचनम् अस्ति। इति दृष्ट्वा यदा दिलीपस्तथा प्रस्थितः ताम् अनुसरन्ती सापि प्रस्थिता आसीत्। निवर्तिता वा इत्यन्या कथा। तत्र दृष्टान्तं दत्तमस्ति, श्रुतेरिवार्थं स्मृतिरन्वगच्छत्। अर्थात् यथा अस्माकं श्रुतिर्वदति स्मृतिस्तदनुकूलमेव आचरति, तयोर्विरोधः न। श्रुतिवचनस्य सुसङ्गतिः कथं स्यात् तथैव स्मृतिवचनं पालयेत्, तयोर्विरोधः प्रायः न भवेत् इति। क्वचित् का विरोधः यदि दृश्यते चेत् तदा श्रुतेः प्रमाणत्वात् तत्र स्मृत्यपेक्षया श्रुतिवचनस्य प्रमाणत्वम् अस्माभिः क्रियते इति। अतः यथा श्रुतिम् अनुगच्छति स्मृति तथैव राजा दिलीपम् अनुगच्छन्ति इदानीम्। एवमेव यद् वैचित्र्यं वर्तते, वैशिष्ट्यं वर्तते, तत् कवीनां काव्येषु अस्माभिः दृश्यते। भवन्तः इदमपि दृष्टमेव, मया श्रुतं यत् अस्माकं ये आचार्याः आसन् तैः आचार्यैरपि व्याख्यातं यत् मातृशब्दस्य पितृशब्दस्य प्रयोगे द्वन्द्वसमासस्य कृते अनेकानि रूपाणि जायन्ते, यस्य एकः प्रयोगः तत्र माता पितरौ इति दत्तम् आसीत्। परञ्च तैः इदमपि उक्तं भवेदेव, न केवलं माता पितरौ भवति अपितु मातर्पितरौ अपि भवति, मातर्पितरावदि च इति वार्तिकम्
पित्रा मात्रा इति सूत्रेण एक समासः क्रियते चेत् तदा पितरामपि भवितुम् अर्हति इति, परञ्च इतोप्यधिकं भवति मातृपितरौ इत्यपि भवति। यतोहि आनङ्ग ऋतो द्वन्द्वे इति सूत्रेण आनङ्ग विकल्पेन भवति, अतः यदि आनङ्ग क्रियते चेत् तदा माता पितरौ इति, आनङ्ग न क्रियते चेत् तदा मातृपितरौ इत्यपि भवति। अतएव मातृपितृचरणकमले भ्यो नमः इति अस्माभिः क्रियते। अतः एकादशं यद् वैशिष्ट्यं प्राक्तनेषु कार्येषु कविषु दृश्यते तद् वैशिष्ट्यम् उद्घाटयितुमेव एतादृश महान्तः अस्माकम् आचार्याः सन्ति। अग्रे भी कदाचित् मया उक्तमेव, सेवाव्रतं यद् अस्ति तस्य अनुपालन विषये तत्र अत्यति श्रद्धा दृश्यते। यदा सिंहः तां कामधेनुम् आक्रमते तदा स राजा दिलीपः वदति, यथा अहं दासः भवान् अपि तथैव दासः, उभयोः दासत्वमेव अस्ति। भेदस्तावदस्ति, अहं तु गुरोर्वसिष्ठस्य दासः परञ्च भगवान् शङ्करस्य दासः इत्येव भेदः अस्ति, परञ्च उभयत्र दासः अस्ति। यथा च अस्य देवदारुवृक्षस्य संरक्षणस्य दायित्वं त्वयि समर्पितम् अस्ति भगवता शिवेन, तथैव अस्याः नन्दिन्याः रक्षणस्य दायित्वं मयि दत्तम् अस्ति। मयि वसिष्ठेन मयि दत्तम् अस्ति, अतः जीवति मयि। यदि नन्दिन्याः हननं भवति, हिंसा भवति, तदा कर्तव्यच्युतस्यामिति। भवतां बुभुक्षा बाध्यते इत्यद्या कथा, अतः बुभुक्षायाः निवर्ते मदीयं शरीरं कायं भवान् स्वीकरोति करोतु, परञ्च एनां गाम् इदानीं त्यजतु इति श्रद्धा भावनया क्रियते, औपचारिकतया न क्रियते। अतः कस्यचित् कृते यदि सेवा क्रियते तथैव श्रद्धया सेवा कर्तव्या, लिप्सया सेवा न कर्तव्या इति। भवन्तः अग्रे द्रक्ष्यन्ति चेत् तत्र यदा नन्दिनी सन्तुष्टा भवति चेत् तदा नन्दिनी वदति, मम पयः पिब इति, यादृशः भवान् तादृशः पुत्रं प्राप्नोति इति आशीर् ददौ। परञ्च तथापि स दिलीपः न तथा न करोति। स वदति, यदि इमां गां नीत्वा गोः दुग्धं निःसृत्य यज्ञाय दास्यामि, अवशिष्टं यत् पयं वत्सः पास्यति, एवं गुरु अनुज्ञया एव पयं मया ग्रहीष्यते इति। तादृशी उत्कण्ठा नास्ति, यद् वरं दत्तं गृहीत्वा गच्छामि इति मम कार्यं तु जातमेव। एतत् यद् वैशिष्ट्यं वर्तते अस्माकं संस्कृतौ इदानीमपि तद् वैशिष्ट्यम् आगच्छेत्, तदेव सम्भवति यत् शास्त्राणां गहनतया अध्ययनं क्रियते। भवताम् आचार्याः आगताः सन्ति, अतः अस्माभिः चिन्तितं यद् मयापि किञ्चित् अवसरः कदा दास्यते न वा दास्यते इति सन्देहः अस्ति, कदाचित् विचारयन्ति वयमेव स्मः। कथं निदेशक महोदयः आगमिष्यन्, ते व्यस्ताः भवन्ति कार्यान्तरे, अतः मया विचार्यते अवसरः एते दास्यते न दास्यते, अतः मध्ये मध्ये स्वयमेव गत्वा किञ्चित् वक्ष्यामि इति चिन्ता मास्तु। यदा अवसरः लक्ष्यते तदा आगमिष्यामि। आचार्याणां पुनः इदानीम् अभिवादनमस्ति, स्वागतमस्ति। भवन्तः आचार्यान् शृण्वन्तु इत्युक्त्वा अहं विरमामि। धन्यवादः। धन्यवादः निर्देशकवर्येभ्यः, गुरुकल्पेभ्यः, आचार्येभ्यः। इदानीं कस्य दिग्विजयः? रघो। दिग्विजय शब्दः अस्ति, अत्र कः समासः वर्तते? दिग्विजय शब्द का अर्थ क्या है? हाँ, दिशाम विजय, षष्ठी तत्पुरुषा। तो दिग्विजय, तो दिशा विजेतुं शक्यन्ते। दिशाएं तो दिक् शब्दस्य वाच्यार्थः यः वर्तते, तो दिशः सन्ति, तो दिशस्तु विजेतुं न शक्यन्ते।
दिशाओं पर का विजय नहीं किया जा सकता। तर्हि दिक् शब्दस्तु यविधा वृत्त्या दिशः बोधयति। मुख्यार्थः बाधितः विजय पदार्थेन सह तस्य संबंधः दिक् पदार्थस्य न भवति। दिक् पदार्थ का संबंध नहीं हुआ तो लक्षणासरण। तो दिक् शब्देन लक्षणया कह अर्थः ग्राह्यः। कौन अर्थ लेंगे? दिक् संबंधी। तो दिक् संबंधी दिशाओं से संबंध रखने वाले नदी भी है, पहाड़ भी है, पर्वताः वृक्षाः नद्यः सन्ति, अनेकाः अनेके राजानः सन्ति, प्रकृतयः प्रजाः सन्ति। तो किसके ऊपर विजय है? दिक् शब्देन लक्षणया प्रजारूपः अर्थः ग्राह्यः। किं प्रजानां विजयः वर्तते? अथवा दिक् शब्देन कः अर्थः? नदीनां पर्वतानां विजयः वर्तते। प्राच्यां दिशि ये पर्वताः नद्यः सन्ति तेषां विजयः अस्ति। तर्हि लक्षणायाः अपि हेतु भवति वस्तु तात्पर्यम्। तो तात्पर्यम् अत्र वर्तते, प्रकरणं वर्तते। लक्षणया अपि अर्थस्य करणे प्रकरणस्य उपयोगिता भवति क्वचित्। तो राजा अस्ति रघुः, तो राजा यः वर्तते राज्ञां विजयः। तेषां राज्ञां हृदयेषु स्वप्रतापस्य बोधनम् एव अत्र दिग्विजयः वर्तते। तर्हि दिशां षष्ठी विभक्ति है। विजयः जो है वो प्रथमांत है और वो भी क्या है? कृदंत है, जी धातु से बना है। एरच तो जयः, विशेषेण जयः विजयः। तो कृदन्तः शब्दः वर्तते विजय शब्दः। और दिशाम इत्यत्र अस्ति षष्ठी। तो षष्ठी विभक्ति का अर्थ तो संबंध होता ही है। तो षष्ठी यहाँ कौन सा संबंध में हो या किस कारक षष्ठी है? ये कारक में भी षष्ठी होती है, कर्ता में भी होती है षष्ठी, कर्म में भी। तो कर्तरी कर्तृकर्मणो कृति इति सूत्रम वर्तते। तर्हि कर्मणि षष्ठी। तो राजकर्मक दिक् प्रशासक राजकर्मकः विजयः अस्ति। तो रघुना दिक्षु प्रशासकानां राज्ञां यः विजयः कृतः तस्य वर्णनम् अस्मिन् सर्गे अस्ति। तत्र यः वर्तते चतुर्थः सर्गः, तस्य केवलः प्रथमः श्लोकः द्रष्टव्यः। तदनन्तरं मम श्लोकाः ये सन्ति ते श्लोकाः पाठनीयाः सन्ति। सराज्यं गुरुणा दत्तं प्रतिपद्याधिकं बभौ दिनान्ते नीलं तेजः सवित्रेव उपासनम्। सराज्यं गुरुणा दत्तं प्रतिपद्याधिकं बभौ दिनान्ते निहितं तेजः सवित्रेव उपासनम्। कश्चिदपि श्लोकः यदा भवति तस्य व्याख्यानं कथं कर्तव्यं? तस्माभिः या व्याख्या क्रियते, क्या वाक्य का व्याख्या भवति? भावार्थमयी। यस्य अयम् अर्थः जातः एवं अस्य श्लोकस्य एष अर्थः सम्पन्नः। तो भावार्थ रूपा भवति। किन्तु अस्माकं परंपरा वर्तते, सा व्याख्यान परंपरा वर्तते पदच्छेदः, पद परिचयः।
पदार्थोक्ति ही पदानाम अर्थाः के सन्ति विग्रह भवति यदि समासः वर्तते तर्हि तस्य विग्रहः भवति पुनः वाक्य योजना भवति अन्वयः अन्वयः अपि द्विधा भवति एकः भवति खण्डान्वयः दण्डान्वयः तो अध्यापन काले पूर्वं खण्डान्वयः आश्रयणीयः इति मदीयः विचारः भवति पूर्वं पदानाम् अर्थाः पदानि कानि सन्ति इति ज्ञातव्यानि तो अत्र वर्तते स्वराज्यं तो प्रथमं पदं किम् अस्ति अत्र सः अस्ति तब विसर्गः अत्र नास्ति तर्हि अशुद्धिं कृतवान् किं कालिदासः इदानीं तु सर्वे भवन्तः स इत्यनन्तरं विसर्गं ददति एव बालिका एका पृष्टवती पुस्तकेषु कुत्रापि विसर्गः न लभ्यते अस्माभिस्तु सर्वत्र सः गच्छति सः पठति इति पाठ्यते तो तत् शुद्धं वर्तते अथवा एतत् शुद्धं वर्तते तदेतत् सुलोपः तत् कथम् एवं कर्तव्यं तर्हि व्याकरणस्य सूत्रं वर्तते संस्कृता भाषा अस्ति न व्याकरणेन परिष्कृता भाषा अस्ति अतः व्याकरणस्य नियमाः अनुसरणीयाः तो सः वर्तते एतत् तदो सुलोपो पूर्णय समासे हलि वर्तते एतत् शब्दः अथवा तद् शब्दः यदा भवति ततः सुविभक्तिः यदा आगच्छति तस्याः लोपः भवति तो सः इति प्रथमान्तं वर्तते पुल्लिंगे अस्ति पुष्प विशिष्टः अयं शब्दः पुनः राज्यं वर्तते अन्यत् पदच्छेदः पूर्वं कर्तव्यः संधि विच्छेदः भवतु तो सः राज्यं गुरुणा दत्तं प्रतिपद्य अधिकं बभौ दिनान्ते दिन अन्ते दिन निहितं तेजः सवित्रा इव हुताशनः अस्ति अत्र व्याकरणशास्त्रमते क्रियायाः प्राधान्यं भवति क्रिया विशेष्यकः शाब्दबोधः रामः गच्छति का वैयाकरण अर्थ बतलाएगा राम का वर्तमान में जाना रामस्य वर्तमान कालिकम गमनम ये बताएंगे वैयाकरण क्रिया को अंत में रखेंगे प्रधान होती है क्रिया वाक्य और नैयायिक यदि बोलेंगे तो कहेंगे वर्तमान क्रिया का कर्ता राम को ले जाएंगे अंत में राम गमनानुकूल कृतिमान राम उत्तर देश संयोगानुकूल व्यापारानुकूल कृतिमान राम तो राम करते हैं तो खंडान्वयस्य या प्रक्रिया भवति तत्र क्रिया एव आश्रियते तत्र व्याकरण शास्त्रं मूलं वर्तते तो बभौ ये क्रियापद कः धातु अत्र वर्तते भा धातु पुनः लकारः कः वर्तते भवत्सु वदिष्यति कश्चित् लिट् लकारः एकवचनम् एकवचनम् एव उत्तम पुरुषः अथवा मध्यम प्रथम पुरुष तो बभौ प्रथम पुरुष बभौ तो बभौ इत्यस्य व्याख्यानं किं भविष्यति धातु कस्मिन् अर्थे वर्तते भादित्तौ शुशुभे
आभात आम उपसर्ग आदितो हाँ, न। भाति हाँ। भाति तो आभाति इति यदि क्रियते तदा तु अत्र लङ् लकारः उच्यते भवता, अत्र तु अस्ति लिट् लकारः। उदाहरणं वर्तते आम हाँ। उपसर्गः भाति। हाँ, तर्हि व्याख्यानं यत् कर्तव्यं विवरणं तत्र स एव लकारः दातव्यः, ज लकारः तत्र वर्तते और धातुः यः वर्तते तस्य धातोः अर्थे अन्यः यः धातुः भवति स अन्यः धातुः तत्र प्रयोक्तव्यः। तो शुभ धातुः अस्ति तो सुशुभे भवति, दीप धातुः अपि वर्तते दिदीपे भविष्यति। और यदि लट् लकारः प्रयुज्यते भाति स्म इति कर्तुं शक्यते। हाँ, भूतकाले कर्तुं शक्यते भाति स्म। तो लिट् लकारः यः भवति परोक्ष कालिकीं क्रियां वदति। परोक्ष पर काले कस्मात् परोक्षम, जो बोलने वाला व्यक्ति है, न बोलने वाला व्यक्ति अभी है, हम बोल रहे हैं, हम हैं, लेकिन हम करेंगे लिट का प्रयोग कि रामा स रघु बभौ, लेकिन रघु कब हुए ये हमारे प्रत्यक्ष नहीं थे। तो या क्रिया वक्तुः परोक्ष भूता वर्तते, परोक्षे जाता, परोक्ष विषयः वर्तते या क्रिया, तत्रैव लिटः प्रयोग। रामः बभूव। राम बभूव आप कह सकते हैं, क्योंकि आप तो हैं, लेकिन राम हुए तो राम आपके सामने कभी, आप 1 घंटा के बाद में आप ये नहीं कह सकते हैं कि अहम रघुवंशम पपाठ, ये नहीं कह सकते, क्योंकि आप प्रत्यक्ष पढ़े हैं, तो आप ऐसा ये नहीं कर सकते। तो स बभौ रघु बभौ, तर्हि कीदृशः स रघु, रघु कीदृशः अस्ति, तस्य विशेषणं कः अस्ति। सः इत्यस्य विशेषणं क्वचिदस्ति अथवा नास्ति। स का विशेषण सः इति प्रथमाया एकवचनं पुल्लिंगे अस्ति न, तर्हि तस्य विशेषणं पुल्लिंगे एव भवेत्। हुताशनः, तो हुताशनः कथं विशेषणं वर्तते, रघु। तो हुताशनः अस्ति पृथक् पदार्थः, अग्नि पृथक् पदार्थः, रघु पृथक् पदार्थः। तो द्वयोः विशेष्य विशेषण भावः कथं भवितुम् अर्हति। यथा घटः पटः, तो घटस्य विशेषणं पटः न भवति, पटस्य विशेषणं घटः न भवति। तर्हि हुताशनः अस्ति उपमानम्, हुताश वो है, हुताशनः अग्नि, तो अग्नि अस्ति उपमानम्। इव शब्दः अस्ति उपमावाचकः, तो इव शब्दस्य अर्थः भवति सादृश्यम्। इव शब्दस्य अर्थः वर्तते सादृश्यम्। तो हुताशनः, तो हुताशन का अन्वय हम किससे करेंगे, ये सह से अब नहीं कर सकते, क्योंकि उपमान जो है वो विशेषण होता है सादृश्य में। उपमान जो होगा, हाँ, जैसे कहेंगे ना चंद्रमा के जैसा ये है, तो इसका अर्थ हुआ हुतासन सादृश्यम, कि हुतासन का सादृश्य अर्थ हुआ। अब सादृश्य का अन्वय हम करेंगे रघु में, कि हुतासन का सादृश्य जिनमें है। तो देखिए, यदा उपमानम भवति
उपमेयं भवति तदा उपमानं विशेषणं भवति और विशेषणम् एव प्रतियोगी उच्यते। प्रतियोगी शब्देन सम्बन्धः भवति, तत्र सम्बन्धात् प्राक् यः भवति स प्रतियोगी, अग्रे यत् भवति तत् अनुयोगी। यथा राज्ञः पुरुषः, राजा का पुरुष तो राजा है प्रतियोगी और वो अनुयोगी, और विभक्ति षष्ठी जो है वो संबंध बता रही है दोनों में, ये है। तो हुतासन प्रतियोगिकम यत् सादृश्यम तस्य सादृश्यस्य आश्रयः अस्ति कः रघु। तब फलित अर्थ होता है कि हुतासन के जैसे रघु, हुतासन के समान वो रघु थे। और यदा व्याकरण मतम अनुश्रीयते तदा यु शब्दस्य अर्थः नास्ति। द्योतकः हुतासन शब्दः एव हुतासन सदृश रूपम अर्थम बोधयति इति अन्यत् वर्तते। तर्हि हुतासन सदृशः स रघुः इति जातम्। तर्हि एवं अत्र किम कृत्वा बभौ, तो प्रतिपद्य, प्रतिपद्य इत्यस्य अर्थः प्राप्य इति कर्तव्यम्। प्रतिपद्य प्रति उपसर्गः वर्तते, पद धातु अल्य प्रत्यय। प्रतिपद्य प्रतिपद्य बभौ। किम प्रतिपद्य बभौ, तो राज्यम प्रतिपद्य, राज्य को प्राप्त करके वो सुशोभित हुए। तो राज्यम कथम प्रतिपन्नम, कथम प्राप्तम, दत्तम राज्यम, न तो स्वतः बलात् गृहीतम यथा औरंगजेबः बलात् शाहजहातः राज्यम गृहीतवान्। तो तथा प्रतीति अत्र न भवतु, अतः अस्ति दत्तम कि समर्पितम। तो केन समर्पितम, तो गुरुना। तो गुरुना रघुना दत्तम राज्यम प्रतिपद्य स बभौ। कथम बभौ, तो अधिकम बभौ, अधिकम बभौ। अधिकम इति कस्यां विभक्तौ अस्ति, क्रिया विशेषणम् अस्ति, तर्हि विभक्ति का अस्ति, नहीं, क्रिया विशेषणे द्वितीयायाः एकवचनं भवति, द्वितीयायाः एकवचनं। तो गुरुणा दत्तं राज्यं प्रतिपद्य स अधिकं बभौ, अधिकं सुशुभे। कथम इव, तत्तर्हि अस्ति हुताशन इव, हुताशन इव। तो हुताशनः, हुताशन के साथ लगाएंगे तो बभौ क्रिया बैठेगी। यथा हुताशनः बभौ, रघु तु बभौ, हुताशनस्तु भाति, इदानीमपि भाति, कालभेदः हुताशन यथा भाति। तो हुताशनस्य भानं सार्वकालिकं वर्तते, रघु अपेक्षया व्यापकं वर्तते। किन्तु रघो भान क्रिया या वर्तते सा रघो भान क्रिया अल्पकालिकी आसीत्, भूतकालिकी आसीत्। तो यथा हुताशनः भाति, तो किं कृत्वा, तर्हि उच्यते प्रतिपद्य। प्रतिपद्य यत्रापि अन्वयः कर्तव्यः। तो हुताशनः यथा अप्रतिपद्य भाति। किं प्रतिपद्य, तो तेजः, तेजः प्रकाशम। कस्य तेजः, तर्हि पुनः तेजः, कीदृशं तेजः,
हाँ निहितम मने स्थापितम। निहि उपसर्गः वर्तते, धा धातुः अस्ति और अक्त प्रत्ययः वर्तते, स्थापितम। तो निहितम तेजा, केन निहितम तो सवित्रा। तो सवित्रा, सवित्री शब्दस्य अर्थः भवति सूर्यः। तो सवित्रा सूर्येण, तो सूर्येण निहितं तेजा। कदा तो दिनान्ते, दिनस्य अन्ते, दिनस्य अन्ते सवित्रा निहितं तेजः प्रतिपद्य हुतासनः यथा भाति तथा गुरुणा दत्तं राज्यं प्रतिपद्य अधिकम बभो। और अधिकम भाति, तो अधिकम यहां पर भी विशेषण लगाएंगे। अत्र उपमानम किं वर्तते? हुताशना, हुताशना। पुनः उपमेयः कः अस्ति? तो सः रघु। उपमावाचकः शब्दः कः अस्ति? इव शब्दः अस्ति। इव शब्दः अस्ति उपमावाचकः। साधारण धर्मः कः वर्तते? प्रतिपद्य माने प्राप्य। प्रापन क्रिया, प्रापन क्रिया उभयत्र वर्तते। हुतासने भी प्रापन क्रिया वर्तते एवं प्रापन क्रिया कुत्र अस्ति? तो रघौ, रघौ अपि प्रापन क्रिया अस्ति वर्तते। किंतु प्रापन क्रियायां भिन्नता अस्ति। प्रापन क्रिया जा रघोः प्रापन क्रिया जा वर्तते, तस्याः कर्म वर्तते राज्यम। गुरु प्रदत्त राज्य प्राप्ति ही वर्तते पुत्र रघो। गुरु के द्वारा दिए गए राज्य की प्राप्ति जो है वो है रघु में। और चंद्रमा में, अग्नि में क्या है? तो सूर्य के द्वारा स्थापित, कहिए सूर्य के द्वारा स्थापित तेज की प्राप्ति है। तो साधारण धर्म यदि एवं क्रियते तर्हि गुरु प्रदत्त राज्य प्राप्ति ही अस्ति रघौ, एवं च सूर्य निहित तेजः प्राप्ति ही अस्ति हुताशने। तर्हि यत्र समान धर्मता कथम? प्राप्त्योः तो भेदः जाता है। रघो प्राप्ति ही अन्यस्य वस्तुनः प्राप्ति ही अस्ति, अत्र तु अन्यस्य वस्तुनः प्राप्ति अस्ति। तर्हि समान धर्मता अत्र कथम अस्ति? राज्यं भिन्नं, राज्यं भिन्नः पदार्थः, तेजः भिन्नः पदार्थः, निहितं मने निधानं अन्यः पदार्थः, दत्तं अन्यः पदार्थः। तर्हि समान धर्मता कथं स्यात्? बभौ इति तु भवितुम् अर्हति। भानक्रिया कर्तृत्वं हुतासनेऽपि भवति, भानक्रियायाः कर्तृत्वं रघौ अपि आसीत्। तर्हि बभौ इति वर्तते साधारण धर्मः इत्यत्र संशयः कश्चिदपि नास्ति। भानम् हुतासन कर्तृकम् अपि भानं भवति एवं रघु कर्तृकम् अपि भानं भवति, अत्र न संदेहः। तत्र अलंकार शास्त्रे नियमः एकः अस्ति कि यत्र साधारण धर्मवाचकं पदं सकृदेव प्रयुक्तं भवति। एक बार ही साधारण धर्मवाचक शब्द का जहां पर प्रयोग किया गया है तो उस को हम कहते हैं साधारण धर्म को अनुगामी।
तो बभौ इति एकत्र एक सकृदेव पदम प्रयुक्तम। तो भानक क्रियायाः संबंधः हुतासनेनापि भवति एवं भानक क्रियायाः संबंधः रघुनापि भवति, किंतु प्रयोगस्तु सकृदेव न वर्तते। हुतासनः यथा भाति, ऐसा तो नहीं कहा कि हुतासन जैसे सुशोभित होते हैं। यथा भाति तथा रघु बभौ, तो भाति बभौ इति उभय पद प्रयोगः यदा स्यात् तदा तो तथा न वक्तुं शक्यते, किंतु बभौ इति सकृदेव प्रयोगः, तो उपमा अपि बहुविधा भवति। यत्र साधारण धर्मः अनुगामी रूपः भवति। साधारण धर्म उपमानेपि अनुगच्छति, उपमेयेपि अनुगच्छति, संबध्यते। तो अनुगामी धर्मः यत्र अस्ति, तो अनुगामी धर्म ये यहाँ हुआ। अब यहाँ देखिए, ये भी साधारण धर्म है, क्योंकि गुरु दत्त राज्य प्राप्ति ही अयम पदार्थ पुनश्च सवित्रे निहित तेजः प्राप्ति ही चंद्रे अस्ति, हाँ हुताशने अस्ति। तर्हि अत्र अंशाः विचारणीयाः, दोनों के अंश विचार कीजिए। पहले में है कि गुरु के, पहले में है गुरु और नीचे वाले में है सवित्री। गुरु और सवित्री दोनों है भिन्न। तो जहां दोनों भिन्न हो तो सादृश्य की महिमा से दोनों को उपमा में अभिन्न समझ लिया जाता है। तो उस साधारण धर्म को कहते हैं बिंब प्रतिबिंब भाव। कि यथा अस्ति सविता तथैव तस्य गुरुः आसीत्, यथा सूर्यः अस्ति तथैव दिलीपः अपि आसीत्। दृष्टांत हो जाएगा। नहीं, दृष्टांत नहीं, ये धर्म की बात। दृष्टांत में दो वाक्य होते हैं, दो वाक्य की बात नहीं की जा रही है। उपमा है, वाक्य है, ये वाक्य में एक में वो वर्तते। तर्हि गुरोः सवितुश्च पराक्रमादिना सादृश्यं वर्तते। पराक्रमादिना अस्ति सादृश्यं। तो सादृश्येन भिन्नानामपि पदार्थानां सादृश्यातिशयवशात् यः अभेदः अध्यवसितः भवति सः तादृशः धर्मः उच्यते बिंब प्रतिबिंब भावः। तर्हि सवितुः गुरोश्च अभेदः, अर्थात सवित्रा अभिन्नः यः वर्तते गुरुः तद्दत्त राज्य प्राप्ति ही अस्ति रघौ। पुनश्च गुर्वभिन्नः यः वर्तते सविता तन्निहित तेजः प्राप्ति ही अस्ति हुताशन्। तो अत्र गुरुवंशे सवित्रंशे च बिंब प्रतिबिंब भावापन्नः भावः वर्तते। पुनश्च मध्ये आगच्छति दत्तम और पुनः अस्ति निहितम। तो निहितम भवति कुत्रचित् स्थापितम, दत्तम अपि स्थापितम एव भवति। पूर्वं मम सत्त्वम् आसीत्, इदानीं तव सत्त्वं भवतु। राज्ये पूर्वं रघोः स्वत्वम् आसीत्, इदानीं स्वत्वस्य स्थापनं तत्रापि वर्तते। अत्रापि तु तेजसः स्थापनम् एव। निहित पदस्य अर्थः दत्त पदस्य च अर्थः वस्तुतः अस्ति एक एव, किन्तु शब्दौ भिन्नौ। तो भिन्नाभ्यां शब्दाभ्यां यत्र एकः एव साधारण धर्मः प्रतिपाद्यते सधर्म भवति वस्तु प्रतिवस्तु भाव। वस्तु प्रतिवस्तु भाव होगा
कि एक ही पदार्थ को आप भिन्न रूप से कर रहे हैं। जैसे प्रतिवस्तुपमा के उदाहरण में आप देखे होंगे, धन्यासी वैदर भी गुणे रुदारे यया समाकृष्यत नैषधोपि इतः स्तुति का खलु चंद्रिकाया यदब्धिमप्युत्तरली करोति। तो वहां पर भी है कि दमयंती के द्वारा नर आकृष्ट किए गए, तो आकर्षण किया तो समाकृष्यता वहां है, और उत्तरलीकरण है तो उत्तरलीकरणम समाकर्षणम च पदार्थ एक एव किंतु प्रतिपादको बोधको शब्दो तत्र भिन्नो भिन्नो अस्ता। तो शब्द जो दोनों है भिन्न है। तो अत्र निहित दत्त पद बोध्यः एक एव अर्थः वर्तते, समर्पण रूपः, दान रूपः, स्थापन रूपः। तो भिन्नाभ्याम शब्दाभ्याम प्रतिपादनम अतः अस्मिन् अंशे अस्ति वस्तु प्रतिवस्तु भावः। तो वस्तु प्रतिवस्तु भावः अत्र वर्तते। पुनः रघुना राज्यं प्राप्तम, पुनश्च अनेन तेजः प्राप्यते। तेज को एक प्राप्त कर रहे हैं चंद्रमा, तेज को प्राप्त कर रहे हैं अग्नि और रघु जो है राज्य को प्राप्त कर रहे हैं। तो राज्य और तेज भी भिन्न पदार्थ हैं, लेकिन दोनों में सादृश्य ढूंढिए कि राज्य जिसको मिलता है, राज्य भी चमका देता है किसी को। आज कोई बड़ा बन जाए, कश्चित यदि पदम लभते झटिति एव पदम तम प्रकाशयति। तो राज्येपि प्रकाशकत्वं वर्तते। पूर्वं कह जानीयात् यत् रघुः यदा राज्यम् अधिगतं तदा स तु राजा जाता। तो राज्यं प्रकाशयति, तेजः अपि प्रकाशयति। तो प्रकाशकत्वम् उभयत्र वर्तते। तो प्रकाशकत्वादि रूपेण सादृश्येन भिन्नयोः अपि राज्य तेजसोः पदार्थयोः अभेदाध्यवसायः यत्र कल्पनीयः। तर्हि अत्रापि बिंब प्रतिबिंब भावः अस्ति एव। तो यहाँ पर साधारण धर्म जो इस अंश में हुआ, इस साधारण धर्म को हम कहेंगे कि बिंब प्रतिबिंब भावापन्न, वस्तु प्रतिवस्तु भावापन्न अत्र वर्तते साधारण धर्म अयम। और बभौ इति यह वर्तते स बभौ तु अनुगामी धर्म वर्तते। तो यथा अर्थ भविष्यति यथा सवित्रा अभिन्नेन गुरुणा दत्तम तेजो भिन्नम राज्यं प्राप्य रघु सह अधिकम बभौ, माने उपधिकम बभौ इति वाक्यार्थ। कथम? तो यथा, तो चंद्र पक्षे अपि भविष्यति, माने चंद्र पक्षे भविष्यति यत् दिलीपा भिन्नेन सवित्रा समर्पितम राज्याभिन्नम तेजः प्राप्य उतासनः यथा अधिकः भाति अधिकः भाति अधिकतया सुशोभते। एवं अस्ति राज्य प्राप्ते पूर्वं रघु भाति स्म अथवा न भाति स्म। यदा राज्यं न प्राप्तम् आसीत् तदा रघो शोभा आसीत् अथवा न आसीत्? न आसीत्।
किंतु अधिकम वर्तते अधिकतया तत्र श्रुतौ कथितं वर्तते राज्येन स अधिकः राज्येन स सोऽधिकः प्रकाशितः जातः। यदि उदासन की अपेक्षा इसमें अधिक भाग हो रहा है तो अधिकत्व यहाँ विपरीत हो सकते हैं क्या? सूर्य अधिक पहले उपमान से उपमेय का अधिक आप यहाँ बताइए। अधिक भाग नहीं ना, उपमान से उपमेय का अधिक भाग नहीं है यहाँ पर। सूर्य तो पहले अधिक भाग व्यतिरेक का लक्षण आप हटाएंगे ना, तो किस उपमान से यहाँ अग्नि का अधिक के प्रतीत हो रहा है ये विचारिए। हाँ, उपमान हमको बता दीजिए कि किस उपमान से अग्नि में अधिक शोभा हो रही है, या किस उपमान से रघु में अधिक शोभा हो रही है। उपमा एव अत्र वर्तते। तर्हि एवं जातम्। अत्र वस्तुतः एकः एव श्लोकः अस्ति न, अत्र होरात्रयं यावत् विचाराः भवितुमर्हन्ति। बहूनि शास्त्रान्तरतत्त्वानि यत्र निगूढानि सन्ति। पूर्वं तु मया उक्तं न्यायमतवासनया कि हुतासनस्य अन्वयः भवति युवपदार्थे, युवपदार्थस्य आश्रयतया अन्वयः भवति रघु पदार्थ। किन्तु यदि वैयाकरणमतम् अनुश्रियते तर्हि युवपदस्य अन्वयः कुत्र कर्तव्यः, यतो हि मुख्या क्रिया तत्र भवति बभौ, भानं भवति। तर्हि एवं कर्तुं शक्यते न, रघुकर्तृकं माने हुतासन कर्तृक भानम् इव रघोः भानम् अस्ति। हुतासनस्य अधिकं भानं यथा भवति तथैव रघोः अधिकं भानम् अभवत्। तो द्वयोः भानक्रिययोः यत्र उपमानोपमेय भावः भवति क्रियायाः प्रधानम्। आप हिंदी में भी कहते हैं कि जैसे राम सुशोभित हो रहे थे वैसे कृष्ण भी सुशोभित हो रहे हैं। तो कहने का मतलब है राम की शोभा के समान कृष्ण की शोभा। फलित रूप में फिर कह दीजिए कि राम के जैसे श्याम है। लेकिन साक्षात यदा शाब्दबोधः भविष्यति तर्हि क्रियायाः प्रधानता तत्र भवति। तो अत्र व्याकरणमतम् आश्रित्यापि शाब्दबोधः यदि प्रदर्शयितुं शक्यते तो कश्चित् शक्नोति तर्हि करोतु, अथवा न्यायमतेन यदि प्रदर्शयितुं शक्यते तो न्यायमतेन यदा प्रदर्शनं भवति न तदा उपमानं भवति हुताशनः। पुनश्च उपमेयः भवति रघुः, यतो हि प्रथमान्तार्थ मुख्य विशेष्यकः शाब्दबोधः भवति न्यायमते। इसलिए वयं साहित्यिका, साहित्यं नाम तत्र सहभावः, सर्वेषां शास्त्राणां सहभावः। तो ये यस्य सिद्धान्तस्य स्वीकारेण रसाभिव्यक्तिः भवेत् स एव सिद्धान्तः अस्माभिः स्वीक्रियते। तर्हि आपकी भावना में उनकी भान क्रिया आ रही है कि रघु आ रहे हैं। अब ये सोचिए कि रघु यदि हम भावना करें इस पद्धति की तो भान क्रिया आ रही है कि भान क्रिया के कर्ता रघु। एक जैसे लगता है कि हम किसी को देख रहे हैं तो चाक्षुष प्रत्यक्ष तो क्रिया का नहीं है। तो भान क्रियावान ये रघु है। तो रघु
रघु दिमाग में आते हैं। शकुंतला शकुंतला आगच्छति भावनाया विषयः शकुंतला भवति, दुष्यन्तः भवति। तथैव भावनाया विषयः यत्र वर्तते रघुः वर्तते। भानक क्रिया कर्तृत्व अधिक भानक क्रिया कर्तृत्व विशिष्टः वर्तते। गुरु प्रदत्त राज्य प्राप्त्यनंतर समुद्भूताधिक भानकर्ता रघुः अत्र अस्ति। तो एवं तु अस्ति। पुनः भाषायाः शिक्षणं वस्तुतः संस्कृतस्य किं वास्तवं स्वरूपं वर्तते काव्यमाध्यमेनैव वस्तुतः संस्कृतस्य वास्तवं स्वरूपं ज्ञातुं शक्यते। तर्हि इदं यत् पद्यं वर्तते तत् पद्यं कर्तरी वर्तते अथवा कर्मणि कर्तृवाच्य है कि कर्मवाच्य है? कर्तृवाच्य है। कथम? तो कर्तरी प्रथमा अस्ति एवं सामान्य कर्तृनुसारं क्रिया भवति, कर्ता के अनुसार क्रिया होती। यदि अस्य कर्मवाच्यं भवितुम् अर्हति अथवा न भवति। कर्मवाच्यं कर्म किमपि अस्ति? अस्मिन् पद्ये किमपि कर्म वर्तते अथवा न? राज्यं कस्य क्रियायाः कर्म अस्ति? क्रिया अपि प्रतिपादन क्रिया एका वर्तते। भवता तु सम्यक् उक्तं। प्रतिपादन क्रिया अस्ति न सा गौण क्रिया अस्ति, लेबन्त क्रिया अस्ति। तो पूर्वकालिकं वर्तते अत्र प्रतिपादनम्, उत्तरकालिकम अस्ति भानम कि पहले प्राप्त किया और उसके बाद सुशोभित हुआ। तो इसीलिए त्वा प्रत्यय लगाया कि मतलब पहले प्राप्त किया तो प्राप्त करना जो हुआ वो कारण हुआ और सुशोभित होना जो हुआ सो हुआ कार्य हुआ। तो तर्हि अत्र तिङन्त क्रिया या भवति, तिङन्त वाच्या या क्रिया भवति तस्याः यत् कर्म वर्तते तत्रैव विचारः क्रियते। तो तिङन्त वाच्याया क्रियाया अत्र कर्म किमपि नास्ति। तो हूबहू तो वही लगे। तो कर्मवाच्य किं भविष्यति? भाववाच्यं भविष्यति। तर्हि बभौ अस्ति, बभौ तो भविष्यति बभे, आत्मनेपदं भविष्यति बभे। तो कथं बभे? तेन बभे, तेन रघुना। अब तेन इति विशेषणं वर्तते, तेन इत्यस्य विशेषणं कथंचित् हुताशनः भवति उपमानं, तो तत्रापि हुताशनेन इति कर्तव्यम्। हाँ, हुताशनेन कर्तव्यम्। तर्हि एवं कर्तुं शक्यते। पूर्वं तु अन्वयः यः वर्तते स तु अस्त्येव सघुना दत्तं राज्यं प्रतिपद्य दिनान्ते सवित्रा निहितं तेजः प्रतिपद्य पुनः आवृत्ति भविष्यति हुतासन इव अधिकं बभौ। पुनस्तदेव भविष्यति केवलं तृतीया भवति तेन गुरुणा दत्तं राज्यं प्रतिपद्य दिनान्ते सवित्रा निहितं तेजः प्रतिपद्यते हुतासनेन इव अधिकं बभौ। तो स राज्यं गुरुणा दत्तं प्रतिपद्याधिकं बभौ दिनान्ते निहितं तेजः सवित्रेव हुताशनम्। किञ्चिदपि यदि पद्यं भवति तत्र एवं विचारः कर्तुं शक्यते। अत्र अन्येपि बहवः विचाराः
आगच्छन्ति। अद्य दत्तः यः श्लोकः वर्तते तत्र अधिकं न वक्ष्यते, यथा आवश्यकं किमस्ति अष्टमः अस्ति मन्ये। सही सर्वस्य लोकस्य युक्तदण्डतया मनः आददेनातिशीतोष्णो नभस्वानिव दक्षिणः। तो सही सर्वस्य लोकस्य युक्तदण्डतया मनः आददेनातिशीतोष्णो नभस्वानिव दक्षिणः। पुनः कालिदासस्य उपमा तु प्रसिद्धा भवति। हाँ, उपमा कालिदासस्य अस्ति। अत्र सः पुनः सः स इत्यनन्तरं क्वचिदपि विसर्गः न लप्स्यते। अन्तः यदा भविष्यति तदेव, किन्तु अस्माभिः यत्र ऋषिवाक्यं स्वीकृतं वर्तते स इत्यनन्तरं विसर्गः दातव्यः एव। तर्हि सः इति पदच्छेदः विसर्गः हि सर्वस्य लोकस्य आददे नातिशीतोष्ण न अतिशीतोष्ण नभस्वान् इव, अत्र तु संधि नास्त्येव, नभस्वान् इव दक्षिणः। वस्तुतः व्याख्यायाः रीति या वर्तते पदच्छेदः पदार्थोक्तिः। तो पदच्छेदः इत्यस्य अर्थः पूर्वं संधि विच्छेदः एव न आसीत्। पूर्वं यतोहि पाण्डुलिपि माध्यमेन पठन्ति स्म सर्वे। तो पाण्डुलिपौ किं भवति, सर्वाणि अक्षराणि सम्मिलितानि एव लिख्यन्ते, तत्र मध्ये विरामः स्पेस न भवति, शिरोरेखा न भवति। तत्र अध्ययने कष्टं भवति। दशरामसराः इति लिखितं वर्तते, पठ्यते दशरामसरा किमस्ति, तो पदपरिचयः तत्र कर्तव्यः भवति। पाण्डुलिपि संपादन काले पदपरिचयः अपेक्षितः कि किं पदम् अत्र वर्तते, पीपर्सो वर्तते या ठमरीच वर्तते अथवा पीपर्सो ठमरीच वर्तते, किं वर्तते, तो पदच्छेदः तत्र। इदानीं पृथक् पृथक् अस्माभिः कृतं, एतेन हानिः अपि जाता साहित्यिकानां। सभङ्गश्लेषः यः अस्ति स नष्टः, पृथक् पृथक् लिख्यते। पुनः तत्रापि अवग्रहचिह्नं दीयते, तो अवग्रहचिह्नेन स तु एकः एव अर्थः तत्र आगच्छति। तो श्लेषस्य तथा मर्यादा आसीत्, तो सहैव लेखनेन, किन्तु सारल्यकारणात् एतदेवं जातं। तथापि अस्माभिः बलात् पृथक् लिखितमपि संयोज्य उच्यते और तत्र स्वीक्रियते, श्लेषः स्वीक्रियते। अत्र क्रियापदं किम् अस्ति, आददे, आन् उपसर्गः, दुदाय दा धातुः अस्ति। पुनः अत्र लट् लकार लीट् लकारः वर्तते, तत्रापि आत्मनेपदं वर्तते। तर्हि आददे अस्य अर्थः जातः किम्, आदत्ते स्म, आदत्ते स्म, गृहीतवान् किल। यदि तवतु प्रत्ययः क्रियते और लिटः यदि व्याख्यानं क्रियते, तत्र किल इति पदं देयं, तेन परोक्षता गम्यते। तत्र महाभाष्ये पेच तेर इत्यादि अस्ति न, तत्रैव पक्ववान् किल इति, तो किल पदं तत्र प्रयुक्तं वर्तते। यतोहि लिटः रूपं वर्तते पेच पेच, तो तर्हि तत्र महाभाष्यकारः तप्रत्ययेन तवतु प्रत्ययान्तेन विवरणं करोति, तर्हि किल पदं स्थापयति, परोक्षवाचकं किमपि भवेत्। तत्पक्ववान् किल, तथा
आदत्तवान किल अथवा गृहीतवान किल। जग्राह और जग्राह दाने न तो ग्राह है वागतः तर्हि गृहीत है व जाता अर्थों की गृहीता परोक्ष रूप अर्थ। तो जग्राह कह जग्राह तो सह रघु रघु जग्राह कीदृशः रघु तो नाति शीतोष्ण नाति शीतोष्ण तो शीतश्च शीतश्चाशो उष्णः शीतोष्णः अति यदि क्रियते तो अति शीतोष्णः और अति इति प्रत्येकम योज्यम तर्हि अति शीतः अति अत्युष्णः पुनः न अति शीतोष्णः युक्त दंडतया अत्र विग्रह पूर्वं कर्तव्यः। युक्तः दंडः यस्य सः तो युक्तः दंडः यस्य सः कः वर्तते तो राजा। तो युक्त दंडः राजा और पुनः युक्त दंडस्य भावः तो युक्त दंडता तया तो युक्त दंडतया। तो हिंदी में तो अर्थ होगा कि दंड के उपयुक्त होने से अनुकूल होने से। यथा अपराध दंडानाम इति पूर्वम उक्तम अस्ति न कि रघुवंशिनः यावन्तः आसन् ते सर्वे यथा अपराधं दंडं ददति स्म अपराधानुकूलं दंडं कुर्वन्ति स्म ते। तो पूर्वं बहुव्रीहि समासः जातः कि युक्तः दंडः यस्य स युक्तः नीतिशास्त्रानुकूलः दंडः यस्य स युक्त दंडः। पुनः युक्त दंड शब्देन बोध्यते युक्त दंड वाला उचित दंड वाला राजा रघु। और पुनः भाव प्रत्ययः तत्र क्रियते तल प्रत्ययः तो भाव प्रत्ययस्य कः अर्थः अत्र जातः। तो उलट करके युक्त दंडता शब्द का अर्थ हो जाएगा युक्त दंड ही युक्त दंड ही हो जाएगा। कहा क्यों कि वो एक नियमः सिद्धांत को विद्याम तत्र वर्तते यद तद अस्ति प्रकृति जन्य बोधे प्रकारी भूतो धर्मः भाव प्रत्ययार्थ। प्रकृति जन्य बोधे तो देखिए प्रकृति का उच्यते तो यस्मात् प्रत्ययः क्रियते। तो युक्त दंड ये जो है सो प्रकृति और प्रत्यय हुआ तल प्रत्यय। तो प्रकृति यहाँ पर जो है युक्त दंड। तो युक्त दंड से हमें बोध क्या होता है युक्त दंड वाला कोई व्यक्ति तो व्यक्ति का तो वो व्यक्ति हो गया विशेष्य और युक्त दंड जो हुआ वो दंड हो गया विशेषण। तो प्रकृति जन्य बोध में जो प्रकार होता है विशेषण जो होता है तो विशेषण हुआ युक्त दंड विशेषणम युक्त दंड स युक्त दंड एव अत्र भाव प्रत्ययः जहाँ तल प्रत्ययः वर्तते तस्य तल प्रत्ययस्य सः अर्थः अस्ति बोध्यः अस्ति। तो युक्त दंडतया इत्यस्य अर्थः जाता युक्त दंडेन। सीधे कह सकते हैं उपयुक्त दंड से इन्होंने सभी के मन को ग्रहण कर लिया आकृष्ट कर लिया। पुनः तो कीदृशः स आसीत् पुनः उपमा तो नभस्वान् इव। तो नभस्वत् शब्दः अस्ति तस्य अर्थः अत्र वायुः वातः अस्ति। नभस् शब्दः अस्ति नपुंसकेपि वर्तते नभस् शब्दः नभा अपि भवति। तो नभा तत्र भाद्र मासः श्रावण मासः
नभसि दयिता प्रत्यासन्ने नभसि इत्यत्र जीवितालम्बनार्थे इति तत्र प्रयुक्तः। हाँ, पुनः नभः आकाशः, किन्तु नभस् शब्दात् तत्र मधु प्रत्ययः जातः। तर्हि तो नभस्वत् आकाशे जब चरति मातरिश्वा अपि उच्यते वायु मातरि अंतरिक्षे ज स्वशीति स मातरिश्वा तो नभस्वान् वायु। अत्र नभस् शब्दः अस्ति वतु प्रत्ययः अस्ति व, तर्हि सकारस्य अत्र यदि रुत्वं क्रियते तर्हि नभोवान् इति भवेत्। तर्हि नभस्वत् इति कथम् अभवत्? तर्हि अस्ति त्वसौ च मत्पर्थे भ संज्ञा भवति यचिभं तर्हि गुरुत्वमेव न जातमस्तु। तर्हि व्याकरणेपि संस्कारः गच्छति मम अतएव उच्यते। अस्तु अत्रैव आगच्छामि, रसभङ्गः मा भवतु। तो नभस्वान् इव पवमानः इव समीरः इव। समीरः कीदृशः भवति? तो दक्षिणः, दक्षिण दिग्भवः। दक्षिण शब्दः अत्र दिग्भवः अथवा दक्षिणा दिक् अस्ति। तो दक्षिणा दिक् अस्ति अस्य इति दक्षिणः, तो अर्श आदित्वात् अच प्रत्ययः कर्तुं शक्यते। तो अस्मिन् पक्षे दक्षिण शब्दस्य अर्थः जातः दक्षिण दिग्भवः और तस्य परस्वे दक्षिणः उदारः कृति कुशलः इत्यादि कर्तुं शक्यते। और एषोऽपि नभस्वान् कीदृशः भवति? तो नातिशीतः नाति उष्णः। तो कः नभस्वान् मनः गृह्णाति। कः नभस्वान् मनः गृह्णाति लोकस्य। तो जह नभस्वान् न अति शीतः भवति न उष्णः न नाति शैत्य गुण संपन्न भवति नात्योष्ण्य गुण संपन्न भवति। जो हवा न अधिक ठंड होती है गर्म, अभी की हवा सभी के मन को हरण नहीं करती है और लू वाली हवा सभी के मन को ग्रहण नहीं करती है। लेकिन बसंत काली की जो हवा है वो गुदगुदी देती हुई सभी के मन को सर्वेषां मनः हरति। तो कथम हरति सा? तो युक्त दंडतया। तो दंड शब्दः अस्ति अत्र प्रतापः सूर्य तेजसः बोधनः। तो यस्मिन् नभस्पति दंडः युक्तः भवति अनुकूलः उचितः भवति संतापः। तो युक्तः दंडः तत्र भवति प्रतापः सूर्यस्य प्रतापः भवति वसंत ऋतौ एव। वसंत ऋतौ न सूर्यस्य दंडः प्रतापः स युक्तः भवति। तो युक्त दंडतया। तो युक्त दंडतया इति विशेषणं यत् अस्ति साधारण धर्मः वर्तते कि युक्त दंडता तत्र अस्ति नभस्वति। तो युक्त प्रतापवत्ता वर्तते। युक्तः तत्र सूर्यसन्तापः युक्त आह्लादकः सह्यः तत्र सन्तापः वर्तते। तो एकः अर्थः अयं जातः। अपरः अर्थः तु तत्र वर्तते दण्डः धर्मशास्त्रानुकूलं तत्र दण्डनं कर्तव्यम्। तो अर्थस्तु भिन्नः अस्ति किन्तु शब्दः यः वर्तते स वर्तते दण्ड शब्दः वर्तते श्लिष्टः। तो अर्थस्तु पृथक् पृथक् अस्ति। तर्हि साधारण धर्मता कथं भवेत्? तर्हि यत्र आलंकारिके व्यवस्था कृता वर्तते कि द्वौ अपि अर्थौ यदि एकेन शब्देन बोध्यो भवतः तर्हि तयोः अर्थयोः अभेदः कल्प्यते। तत्र रसगंगाधरे अस्ति श्लेष भित्तिका भेदाध्यवसानम्। श्लेषः एव भित्तिः वर्तते आधारः अभेदाध्यवसानस्य अभेद निश्चयश्च। तो अत्र एवं विचारयितुं शक्यते कि शब्दः एकः अस्ति तेन शब्देन द्वौ अर्थो बोध्यते पृथक् पृथक्। तयोः द्वयोः अर्थयोः अभेदम् एते आलंकारिकाः कथं ब्रुवन्ति? कारणं तत्र किं स्यात्?
तत्र कारणान्वेषणे प्रतीयते यत् वैयाकरणानां मते शब्दः यः भवति सोऽपि शाब्दबोधे विशेषण रूपेण भाषते न सोऽस्ति प्रत्योलोके इत्यादि तत्र कथितं वर्तते। तो यद्यपि अर्थौ भिन्नौ किन्तु एकेन शब्देन यो द्वौ अर्थौ उपस्थितौ बुद्धौ भवतः तयोः विशेषणत्वेन एकः एव शब्दः युक्त दण्ड शब्दः एव भवति। तो युक्त दण्ड शब्द वाच्यत्वं तु उभयोः वर्तते। वाच्यत्व धर्म जो है युक्त दंड शब्द से बोध्यत्व धर्म है, सो दोनों में एक है। तो उसी के चलते वो दोनों अर्थों में हम उनको एक मान लेते हैं। तो यहाँ पर श्लिष्टोपमा कहते हैं, श्लेष भित्तिका भेदाध्यवसित धर्म ये हुआ, साधारण धर्म ये हुआ। और नाति उष्णा नाति तीक्ष्णा है, तो उष्णता तीक्ष्णता दोनों में है, लेकिन वहां उष्णता दूसरी है और रघौ उष्णता अन्या वर्तते एवं अत्र। तो किंतु एतादृशः भेदः न स्वीकृत्य तत्र एक एव अनुगामी धर्म भवतु नाति शीतो शीतोष्णो इति। एवं दक्षिण शब्दः यः वर्तते सोऽपि दक्षिण शब्दः अत्र बिंब प्रतिबिंब भावापन्नं धर्मम् उदयति। यतो हि नभस्वत् पक्षे दक्षिण शब्दस्य अर्थः जातः दक्षिण दिग्भवः और तत्र दाक्षिण्यवान् इत्यर्थः जातः। तर्हि एवं जातं स युक्त दण्डतया नाति शीतोष्णा। अत्र नाति शीतोष्णत्वं वर्तते रघौ, तत्र हेतुः अस्ति युक्त दण्डतया। युक्त दण्डत्वमेव हेतुः। रघु नाति शीतः नाति उष्णः युक्त दण्डत्वात्, युक्त दण्ड वाला। तो युक्त दण्डतया इत्यस्य अन्वयः अत्र नाति शीतोष्णः इत्यनेन पदेन कर्तव्यः। तो पूर्वमपि मया उक्तं यत् साहित्यिकाः कञ्चिदपि सिद्धान्तं स्वीकुर्वन्ति। साहित्यशास्त्रे तु रुधिरमांसादयः ये सन्ति विष्ठादयः तेऽपि आनन्दजनकाः एव भवन्ति। विभत्सरसे यदा ते वर्ण्यन्ते तदा एतत् स्वीक्रियते। अतः युक्त दण्डतया इत्यस्य पार्ष्ठिकः अन्वयः अथवा न्यायसम्मतः अन्वयः ज भवति त नाति शीतोष्ण शब्देन अन्वयः विधेयः। अन्यथा तु वैयाकरणानां मते यदि अरुणाधिकरण न्यायः वर्तते तो सर्वेषां कारकाणाम् अन्वयः तत्र बभौ तत्रैव भवति। एक अरुणाधिकरण न्याय है, उसमें अन्वय ऐसा करते हैं वो लोग, कहेंगे कि सबभौ है, सबभौ युक्त दण्डतया बभौ नाति शीतोष्णः बभौ। ये सभी विशेषणों का अन्वय उसी क्रिया में ही ये कर देते हैं। तो उधर जाने की तत्र गमनस्य अवसरः नास्ति, केवलं सूच्यते यदि कश्चित् शोधं कर्तुम् अग्रे प्रवर्तते तथा एवं शोधं कर्तुं शक्नोति। यावन्तः रघुवंशस्य श्लोकाः सन्ति तत्र शाब्दबोधः प्रदर्शनीयाः न्यायमतेन एवं वैयाकरणमतेन। यदि एवं कर्तुम् इच्छति तर्हि तस्यापि अवसरः अत्र वर्तते। अनेन सूचितं यत् राजा यथापराध दण्डदायकः आसीत्, यथापराध दण्डानाम् इति यत् पूर्वम् उक्तं तस्यैव अत्र समर्थनं जातम् अस्ति। तो तत्र निर्देशः अपि वर्तते अदन्यान् दण्डयन् राजा इत्यादि भवतु। अग्रे गच्छामः। सहि सर्वस्य लोकस्य युक्तदण्डतया मनः आददेनाति शीतोष्णो न भस्मान् यथा तथा सवयः। कोई ना हाथ कर दीजिए हो गया। हम सभी का
सौभाग्य अस्माकं समेषां सौभाग्यमस्ति एतादृशाः गुरवः अस्मान् पाठयितुम् अत्र आगताः सन्ति। हम सबका सौभाग्य है कि गुरुदेव यहाँ आए हैं, हम लोग बहुत सुनो 7 दिन अधिक से अधिक लाभ ले, ये सौभाग्य शायद सबको प्राप्त नहीं होगा। अभी आप एक श्लोक का किस प्रकार का व्याख्यान सुने हैं, जिसे हम इसका रिकॉर्ड भी करा रहे हैं। ध्यान से सुनिए, सबका सौभाग्य है कि गुरुदेव हम लोग पढ़ा रहे थे ना। ध्यान सुनिए, निर्बंध सब आ गए, सब लोग आ गए हैं। उपस्थिति बात नहीं, चलो।